अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं दरार्यभयमुद्राक्ष मालापट्टिकयायुतम् पारिजाततरोर्मूलवासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहारेर्ध्यानसंस्थितम् सर्वाभीष्टप्रदं नॄणां हनुमन्तमुपास्महे स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः। ब्रह्मोवाच ब्रह्मान् पुरा विवादो भून्नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु। एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवम्। घटिकाचलसंस्थान घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिकादेवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदर्शयामि हरे पदम्। घटिकाचलसंस्थाने घटिकां वसते यदि समुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः। ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे। तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धेः पश्चिमे भागे दक्षिणाब्धेस्तदोत्तरे। वेङ्कटादक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तप्तस्यप्यन्ति सादरम्। पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमान् स्त्रीशूद्राणामुदाहृतम्। तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः। सेवते मण्डलं नित्यं तथा वै ह्यर्धमण्डलम् वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः। तस्मात् त्वमपि भो पुत्र निवासं घटिकाचले कथं वासः प्रकर्तव्यो घटिकाचलमस्तके। केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः। कियत्कालं तत्र वासं कर्तव्यं तन्ममावद। ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः 12 तु नित्यमष्टसहस्रकम् जपे नियमतः शुद्धस्तभक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः। मण्डलं तत्र वस्तव्यं
भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दमिन्दुबिम्बनिभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या त्वत्पादजलजं मुदा चतुर्धांसेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगामजयमन्विच्छ इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरे प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं दरार्यभयमुद्राक्ष मालापट्टिकयायुतम् पारिजाततरोर्मूलवासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहारेर्ध्यानसंस्थितम् सर्वाभीष्टप्रदं नॄणां हनुमन्तमुपास्महे स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः ब्रह्मोवाच ब्रह्मान् पुरा विवादो भून्नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवम् घटिकाचलसंस्थान घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिकादेवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदस्यामि हरे पदम् घटिकाचलसंस्थाने घटिकां वसते यदि समुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धेः पश्चिमे भागे दक्षिणाब्धेस्तदोत्तरे वेङ्कटादक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तप्तस्यप्यन्ति सादरम् पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमान् स्त्रीशूद्राणामुदाहृतम् तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः
सेवते मण्डलं नित्यं तथा वै ह्यर्धमण्डलम् वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि भो पुत्र निवासं घटिकाचले कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावद ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकम् जपे नियमतः शुद्धस्तभक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दमिन्दुबिम्बनिभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या त्वत्पादजलजं मुदा चतुर्धांसेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगामजयमन्विच्छ इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरे प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं दरार्यभयमुद्राक्ष मालापट्टिकयायुतम् पारिजाततरोर्मूलवासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहारेर्ध्यानसंस्थितम् सर्वाभीष्टप्रदं नॄणां हनुमन्तमुपास्महे स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः ब्रह्मोवाच ब्रह्मान् पुरा विवादो भून्नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवम् घटिकाचलसंस्थान घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिकादेवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदस्यामि हरे पदम् घटिकाचलसंस्थाने घटिकां वसते यदि
समुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः। ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे। तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धेः पश्चिमे भागे दक्षिणाब्धेस्तदोत्तरे। वेङ्कटादक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तप्तस्यप्यन्ति सादरम्। पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमान् स्त्रीशूद्राणामुदाहृतम्। तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः। सेवते मण्डलं नित्यं तथा वै ह्यर्धमण्डलम् वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः। तस्मात् त्वमपि भो पुत्र निवासं घटिकाचले कथं वासः प्रकर्तव्यो घटिकाचलमस्तके। केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः। कियत्कालं तत्र वासं कर्तव्यं तन्ममावद। ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः 12 तु नित्यमष्टसहस्रकम् जपे नियमतः शुद्धस्तभक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः। मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः। तमञ्जनानन्दमिन्दुबिम्बनिभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम्। एवं ध्यात्वा सदा भक्त्या त्वत्पादजलजं मुदा चतुर्धांसेन होमं वा कर्तव्यं पायसेन च। विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगामजयमन्विच्य इन्द्रियाणां महामनाः। एवं नियमयुक्तः सन् यः करोति हरे प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः। इति ब्रह्माण्डपुराणतः श्रीघटिकाचलहनुमस्तोत्रं सम्पूर्णम्।